श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये पाण्डवराज्यलाभो नाम एकोनविंशोऽध्यायः। एवं शुभोच्च गुणवत्सु जनार्दनेन युक्तेषु पाण्डुषु चरत्स्वधिकं शुभानि। नास्तिक्यनीतिमतुलां गुरुदेवतादिसत्स्वञ्जसैव जगृहुर्धृतराष्ट्रपुत्राः। नाम्ना कलिङ्ग इति चासुरको द्विजोऽभूत् शिष्यः सुरेतरगुरोः शकुनेर्गुरुः सः। नीतिं सकुत्सिततमान् धृतराष्ट्रपुत्रेष्वाधाद्रहो वचनतः शकुनेः समस्ताम्। छद्मैव यत्र परमन्नसुराश्च पूज्या स्वार्थेन वञ्चनकृते जगतोऽखिलञ्च। धर्मादिकार्यमपि यस्य महोपधिः स्यात् श्रेष्ठः स एव निखिलासुरदैत्यसङ्घात्। इत्यादिकुत्सिततमान् जगृहुः स्म विद्यामज्ञात एव धृतराष्ट्रमुखैः समस्तैः। तेषां स्वभावबलतो रुचिता च सैव विस्तारिता च निजबुद्धिबलादतोऽपि। सम्पूर्णदुर्मतिरथो धृतराष्ट्रसूनुस्तातप्यमानहृदयो निखिलान्यहानि। दृष्ट्वा श्रियं परमिकां विजयं च पार्थेष्वाहेदमेत्य पितरं सहसौबलेन। ज्येष्ठस्य तेऽपि हि वयं हृदयप्रजाता नार्हत्वमेव गमिता भवतैव राज्ये। भ्रातुः कनीयस उतापि हि दारजाता अन्यैश्च राज्यपदवीं भवतैव नीताः। राज्यं महच्च समवाप्स्यति धर्मसूनुस्त्वत्तोऽथवानुजबलात् प्रसभं वयन्तु। दासा भवेम निजतन्तुभिरेव साकं कुन्तीसुतस्य परतोऽपि तदन्वयस्य। नात्मार्थमस्ति मम दुःखमथातिशुद्धलोकप्रसिद्धयशसस्तव कीर्तिनाशः। अस्मन्निमित्त इति दुःखमतो हि सर्वेऽपीच्छाममर्तुमथ नः कुरु चाप्यनुज्ञाम्। एवं स्वपुत्रवचनं स निशम्य राजा प्रोवाच नानुगुणमेतदहो मनस्ते। को नाम पाण्डुतनयेषु गुणोत्तमेषु प्रीतिन्न याति निजवीर्यभवोच्चयेषु। ते हि स्वबाहुबलतोऽखिलभूपभूतिं मय्याकृशन्ति न च वः प्रतिषेधकास्ते। तस्माच्छमं व्रजशुभाय कुलस्य तातक्षेमाय नो भवति वो बलवद्विरोधः। एवं ब्रुवत्यपि नृपे पुनराह पाप आश्रित्य सौबलमतं यदि नैव पार्थान्। अन्यत्र यापयसि नागपुरात् परे तान् दृष्ट्वाखिलानपि हिनो मुदमेहि पार्थैः। एवं निशम्य गदितं सुतहार्दपाशैराकृष्यताशु स नृपोरिधरेच्छयैव। प्रोवाच पुत्रमपि ते बलिनो हि पार्थाः शक्याः पुरात्तु न च यापयितुं कथञ्चित्। इत्युक्त आह पितरं शकुनिन्निरीक्ष्य सृष्टो मया विधिरिहाद्य शृणुष्वतञ्च। आसंस्त्रयोदशसमाहि पुरं प्रविष्टेष्वेतेषु तावदयमेव विधिर्मयेष्टः। द्रौणेर्हि नास्ति सदृशो बलवान् प्रतापी सोऽयं मया बहुविधैः परमैरुपायैः। नीतो वशं वशगतोऽस्य च मातुलेन साकं पिता तमनुचैष नदीप्रसूतः। एवं हि सैनिकगणा अपि दानमानैः प्रायो वशं मम गता अपि चैष कर्णः। अस्त्रे बलेऽप्यधिक एव सुरेन्द्रसूनोर्जेष्ये च मन्त्रबलतस्त्वहमेव भीमम्। 30 परमकाः सुरदुर्लभाश्च दुर्वाससो हि मनवोद्यमया गृहीताः। अन्यत्र ते प्रविहिता न हि वीर्यवन्तः स्युर्भीम इत्यहममून्न नियोजयामि। ते वीर्यदा विजयदा अपि वह्निवारिस्तम्भादिदाः सकलदेवनिकायरोधाः। वृष्ट्याद्यभीप्सितसमस्तकरा अमूभिर्जेष्यामि भीमममुमेकमयातयामैः। सौहार्दमेषु यदि चातितरां करोषि तत्रापि नैव हि मया क्रियते विरोधः।
वत्स्यन्तु वारणवते भवतु स्म राष्ट्रं तेषां तदेव मम नागपुरं त्वदर्थे एवं स्वपुत्रपरिपालनतो यशस्ते भूयाद्विनश्यति परप्रसवाति पुष्टौ जाते बले तव विरोधकृतश्च ते स्युस्वार्थं हि तावदनुयान्त्यपि केवलं त्वाम् क्षत्तैक एव सततं परिपोषकोऽलं तेषां मम द्विडथमन्त्रबलादमुष्य पौराश्च जानपदकाः सततं द्विषन्ति मां तेष्वतीव दृढसौहृदचेतसश्च एतेषु दूरगमितेषु निराश्रयत्वान् मामेव दुर्बलतया परितश्रयन्ते भीष्मादयश्च न हि तन्निकटे विरोधं कुर्युर्विनश्यति गतेषु हि सौहृदं तत् भेदः कुलस्य भविता कुलनाशहेतुरस्माभिरेषु सहितेषु पुरे वसत्सु तस्मादुपायबलतः प्रतियापनीयास्ते वारणावतमितो विहितोऽप्युपायः विष्णुर्जयन्त इति शम्भुसहायास्ते देवोत्सवश्च सुमहान् भवितात्र सुष्ठु भक्ताश्च ते हि नितरामरिशङ्खपाणौ त्वच्चोदिताः समुपयान्ति तमुत्सवन्द्राक् आज्ञाप्यमत्पुरुषतां पुरुषैर्मदीयैर्मध्यस्थवद्बहुगुणा उदिताश्च तत्र तेषां पुरोत्र गमनाभिरुचिश्च जाता द्रष्टुं पुरं बहुगुणं ननु पाण्डवानाम् इत्युक्तवत्यथ सुते स तथेत्युवाच प्राप्तेषु पाण्डुतनयेषु तथैव चोचे ज्ञात्वैव तेऽपि नृपतेर्हृदयं समस्तं जग्मुः पितेति पृथया सह नीतिहेतोः भीमस्तदाह भवितात्र हि भैक्षचार इत्येव सम्यगनुविद्य निजन्न कर्म त्याज्यन्त्विति प्रतिजगाद निजाग्रजाय यामो वयन्न तु गृहात् स हि न स्वधर्मः निष्कालयन्ति यदि नो निजधर्मसंस्थान् योत्स्यामहेऽत्र न हि दस्युवधोऽप्यधर्मः इत्यूचिवां सममुमाह च धर्मसूनुः कीर्तिर्विनश्यति हि नो गुरुभिर्विरोधे इत्युक्तवाक्यममुमग्रजमन्वगात् स भीमः प्रदर्श्य निजधर्ममथानुवृत्त्यै दोषो भवेदुभयतो यत एव तेन वाच्यः स्वधर्म उत न स्थितिरत्र कार्या कीर्त्यर्थमेव निजधर्मपरिप्रहाणे प्राप्ते ग्रजस्य वचनात् प्रविहातुमेव भीमस्य दोषमुभयं प्रविहन्तुमीशो ज्येष्ठं चकार हरिरत्र सुतं वृषस्य हन्तव्यतामुपगतेषु सुयोधनादिष्वन्यो वधान्न हि भवेन्निजधर्म एव पूर्वं वधेन हि समस्तश एव दोषास्तेषां प्रयान्ति विवृतिं च तदर्थतोऽपि क्षत्ताथ चाह सुवचोऽन्त्यज भाषयैव धर्मात्मजं विषहुताशभयात् प्रतीताः आध्वन्त्विति स्म स तथेति वचोऽप्युदीर्य प्रायाच्च वारणवतं पृथयानुजैश्च तान् हन्तुमेव च तदा धृतराष्ट्रसूनुर्लाक्षागृहं सपदि काञ्चनरत्नगूढम् कृत्वाभ्ययात यदमुत्र हि विष्णुपद्या स्वामात्यमेव च पुरोचननामधेयम् पूर्वं प्रहस्त इति यस्त्वभवत्सुपापस्सोऽभ्येत्य पाण्डुतनया न भवच्च मन्त्री दुर्योधनं प्रतिविहाय भवत्सकाशमायात इत्यवददेषु सकूटवाक्यम् दिव्यं गृहं च भवतां हि मयोपनीतं प्रीत्यैव पापमनुयातुमहन्न शक्तः युष्मासु धर्मधृतिमत्सु सदा निवत्स्य इत्यूचिवां सममुमाहुरहो सुभद्रम् दृष्ट्वैव जातुषगृहं वसया समेतं तद्गन्धतो वृषसुतः पवमानजातम् तञ्चातिपापमवदत्सु मुखैष पापो हन्तुन्न इच्छति सदा भव च प्रतीतः क्षत्ताथ नीतिबलतोऽखिललोकवृत्तं जानन् स्वचारमुखतः खनकाय चोचे उक्त्वैव धर्मतनयाय मदीयवाक्यं पूर्वोक्तमाशु कुरु तत्र बिलं सुदूरम् चक्रे स चैवमथ वर्त्मवृतिच्छलेन द्वारं च तस्य सपिधाय ययौ गृहं स्वम् भीमः पुरोचन उभावपितौ वधाय छिद्रार्थिनौ मिथ उतोषतुरब्दकार्धम्
तस्याग्रजा च सहिता सुतपञ्चकेन तत्रागमत्तदनु मारुतिरेष कालः। इत्थं विचिन्त्य स निशम्य च तान् प्रसुप्तान् भ्रातॄंश्च मातरमथाशु बिलेऽन्यधात् प्राक्। तं भागिनेयसहितं भगिनीं च तस्य पापान् ददाह सगृहां पवमानसूनुः। साप्यागता हि गरलेन निहन्तुमेतान् भीमस्य पूर्वभुजिनो न शशाक चैतत्। तप्तन्तया ससुतया च तपोनितान्तं स्यां सूनुभिः सह बलाददितिस्तथाब्दात्। तस्या अदाच्च गिरिशो यदि पुत्रकैस्त्वं युक्ता न यासि मृतिमेष वरस्तवेति। जानन्निदं सकलमेव स भीमसेनो हत्वा सुतैः सह कुबुद्धिमिमां हितञ्च। भ्रातृंश्च मातरमुदूह्य ययौ बिलात् स निर्गत्य भीतिवशतो बलतां प्रयातान्। ज्ञात्वा पुरोचनवधं यदि भीष्ममुख्यैर्वैचित्रवीर्यतनया अभियोधयेयुः। किन्नो भवेदिति भयं सुमहद्विवेश भीमन्त्रिते च तनयान् सकलान् पृथायाः। भीमो भयोऽपि गुरुभिः स्वमुखेन युद्धमप्रीयमाण उत धर्मजवाक्यहेतोः। ऊह्यैव तानपि ययौ द्युनदीं च तीर्त्वा क्षत्रातिसृष्टमधिरुह्य जलप्रयाणम्। विश्वासिता विदुरपूर्ववचोभिरेव दाशोदिताभिरधिरुह्य च भीमपृष्ठम्। सर्वे ययुर्वनमथाभ्युदिते च सूर्ये दृष्ट्वैव सप्तमृतका नरुदंश्च पौराः। हा पाण्डवानदः देश हि धार्तराष्ट्रो धर्मस्थितान् कुमतिरेव पुरोचनेन। सोऽप्येष दग्ध इह दैववशात् सुपापः को नाम सत्सु विषमः प्रभवेत् सुखाय। पौरेभ्य एव निखिलेन च भीष्ममुख्या वैचित्रवीर्यसहितास्तु निशम्यहेति। ऊचुः सुदुःखितधियोऽथ सुयोधनाद्याः क्षत्ता मृषैव रुरुदुर्युयुजुश्च कर्म। भीमोऽप्युदूह्य वनमापहिडिम्बकस्य भ्रातॄन् पृथाञ्च तृषितैरभियाचितश्च। पानीयमुत्तरपटेऽम्बुजपत्रनद्धन्दूरादुदूह्य ददृशे स्वपतोऽथ तांश्च। रक्षार्थमेव परिजाग्रति भीमसेने रक्षस्व सारमभियापयते हिडिम्बीम्। सारूपमेत्य शुभमेव ददर्श भीमं साक्षात् समस्तशुभलक्षणसारभूतम्। सा राक्षसी तनुमवाप सुरेन्द्रलोकश्रीरेव शक्रदयिता त्वपरैव शच्याः। शापात् स्पृधा पतिमवाप्य च मारुतं सा प्राप्तुं तनुमया च त भीमसेनम्। तां भीम आह कमनीयतनुन्न पूर्वं ज्येष्ठादुपैमि वनितान्न हि धर्म एषः। सा चाह कामवशगा पुनरेतदेव स्वावेशयुग्धी मरुदग्र्यपरिग्रहस्य। सा भारती वरमिमं प्रददावमुष्यै स्वावेशमात्मदयितस्य च सङ्गमेन। शापाद्विमुक्तिमतितीव्रतः प्रसन्ना तेनापसा निजतनुं पवमानसूनोः। ज्ञानञ्च नैजमभिदर्शयितुं पुनश्च प्राहेश्वरोऽखिलजगद्गुरुरिन्दिरेशः। व्यासस्वरूप इह चेत्य परश्व एव मान्ते प्रदास्यति तदा प्रकरोषि मेऽर्थ्यम्। काले तदैव कुपितः प्रययौ हिडिम्बो भीमन्निहन्तुमपि ताञ्च निजस्वसारम्। भक्षार्थमेव हि पुरा स तु तान्ययुङ्क्तनेतुञ्च तानथ समासददाशु भीमम्। सा भीममेव शरणं प्रजगामताञ्च भ्रातॄंश्च मातरमथावितुमभ्ययात्तम्। भीमः सुदूरमपकृष्य सहोदराणान्निद्राप्रभङ्गभयतो युयुधे मुना च। तौ मुष्टिभिस्तरुभिरश्मभिरद्रिभिश्च युद्ध्वा नितान्तरवतः प्रतिबोधितांस्तान्। सञ्चक्रतुस्तदनु सोदरसम्भ्रमन्तं दृष्ट्वैव मारुतिरहन्नुरसि स्म रक्षः। तद्भीमबाहुबलताडितमीशवाक्यात् सर्वैरजेयमपि भूमितले पपात। वक्त्रस्रवद्बहुलशोणितमापमृत्युं प्रायात्तमोन्धमपि नित्यमथ क्रमेण। हत्वैव शर्ववररक्षितराक्षसन्तं सर्वैरवध्यमपि सोदरमातृयुक्तः।
भीमो यौ तमनुसा प्रययौ हिडिम्बी कुन्ती युधिष्ठिरमथास्य कृते ययाचे ताभ्यामनूक्तमपि यन्न करोति भीमः प्रादुर्बभूव निखिलो रुगुणाभिपूर्णः व्यासात्मको हरिरनन्तसुखाम्बुराशिर्विद्यामरीचिविततः सकलोत्तमोऽलम् दृष्ट्वैव तं परममोदिन आशुपार्था मात्रा सहैव परिपूज्य गुरुं विरिञ्चेः सल्लालिताश्च हरिणा परमातिहार्दप्रोत्फुल्लपद्मनयनेन सदोपविष्टाः तान् भक्तिनम्रशिरसः समुदीक्ष्य कृष्णो भीमं जगादनत आशु हिडिम्बया च एतां गृहाण युवतीं सुरसद्मशोभाञ्जाते सुते सहसुता प्रतियातु चैषा एवं ब्रुवत्यगणितो रुगुणे रमेश ओमित्युदीर्य कृतवांश्च तथैव भीमः स्कन्धेन चोह्य विबुधाचरितप्रदेशान् भीमं प्रयात्युदय एव रवेर्हिडिम्बी सानन्दनादिषु वनेषु विहृत्य तेन सायं प्रयाति पृथया सहितांश्च पार्थान् एवं ययावपि तयोरिह वत्सरार्धो जातश्च सूनुरतिवीर्यबलोपपन्नः देवोऽपि राक्षसतनुर्निरतिः पुराय आवेशयुक्च गिरिशस्य घटोत्कचाख्यः पूर्वं घटोपममुष्य शिरो बभूव केशा निमेषत उदासुरतो हि नाम जाते सुते समयतो भगवत्कृतात् स भीमो जगादससुतां गमनायताञ्च स्मृत्याभियान उभयोरपि सा प्रतिज्ञां तेषां विधाय च ययौ सुरलोकमेव व्यासोऽपि पाण्डुतनयैः सहितो बकस्य रौद्राद्वराज्ययवधापगतस्य नित्यम् यातो वधाय परमागणितो रुधामा पूर्णाक्षयोरुसुख आशु तदैकचक्राम् तान् ब्राह्मणस्य च गृहे प्रणिधाय कृष्णः शिष्या ममैत इति विप्रकुमाररूपान् आयामि काल इति ताननुशास्य चायात्ते तत्र वासमथ चक्रुरनूच्य वेदान् भिक्षामटत्सु सततं प्रतिहुङ्कृतेन भीमो विशां सदन एव गृहप्रमाणम् भाण्डङ्कुलालविहितं प्रतिगृह्य गच्छत्याशङ्कयावगमनस्य तमाह धर्मः स्थूलं हि सद्मपृथिवी सहितं त्वरक्ष उद्धृत्य वह्निमुखतस्तदुचैकदोष्णा भाण्डं तदर्थमुरुकुम्भकरेण दत्तं भिक्षाञ्च तेन चरसि प्रतिहुङ्कृतेन धर्मस्य ते सुनियतेर्बलतश्च बोधो भूयात् सुयोधनजनस्य ततो भयं मे मात्रा सहैव वसफल्गुनपूर्वकैस्त्वमानीतमेव परिभुङ्क्ष्व न तु व्रजेथाः इत्युक्त आशु स चकार तथैव भीमस्तेऽपि स्वधर्मपरिरक्षणहेतुमौनाः भिक्षाञ्चरन्त्यथ चतुर्ष्वपि तेषु यातेष्वेकत्र मातृसहितः स कदाचिदास्ते तत्काल एव रुदितन्निजवासहेतोर्विप्रस्य दारसहितस्य निशम्य भीमः स्त्रीबालसंयुतगृहे शिशुलालनादौ लज्जेदिति स्म जननीमवदन्न चागात् जानीहि विप्ररुदितं कुत इत्यतश्च योग्यं विधास्य इति सा प्रययौ च शीघ्रम् सा संवृतैव सकलं वचनं गृहेस्य शुश्राव विप्रवर आह तदा प्रियां सह दातव्य एव हि करोद्य च रक्षसोऽस्य साक्षाद्बकस्य गिरिसन्निभभक्षभोज्यः पुंसानसा च सहितो नडुहा पुमांस्तु नैवास्ति नो प्रददताञ्च समस्तनाशः अन्यत्र याम इति पूर्वमुदाहृतं मे नैतत्प्रिये तव मनोगतमासतेन यास्यामि राक्षसमुखं स्वयमेव मर्तुं भार्यै नमाह न भवानहमत्र यामि अर्थे तवाद्यतनुसन्त्यजनादहं स्यां लोके सती प्रचरिते तदृते त्वधश्च कन्याः चैनमहमेमि न कन्ययार्थ इत्युक्त आह धिगिति स्म स विप्रवर्यः कन्योदिता बतकुलद्वयतारिणीति जाया सखेति वचनं श्रुतिगं सुतश्च आत्मैव तेन न तु जीवनहेतुतोऽहं धीपूर्वकं द्रशनके प्रतिपादयामि
एवं रुदत्सु सहितेषु कुमारकोऽस्य प्राह स्वहस्तगतृणं प्रतिदर्श्य चैषाम् एतेन राक्षसमहन्निहनिष्य एवेत्युक्ते सुवाक्यमनुसा प्रविवेश कुन्ती पृष्टस्तया हसतु विप्रवरोपकस्य वीर्यं बलं च दितिजारिभिरप्यसह्यम् संवत्सरत्रयुते दशके करं च प्रातिस्विकं दशमुखस्य च मातुलस्य श्रुत्वा तमुग्रबलमत्युरुवीर्यमेव रामायणे रघुवरोरुषरातिभीतम् विष्टं बिलेष्वथ नृपान् वशमाशु कृत्वा भीत्यैव तैस्तदनुदत्तकरन्ननन्द एवं बलाढ्यममुमाशु निहत्य भीमः कीर्तिं च धर्ममधिकं प्रतियास्यतीह सर्वे वयं च तमनुप्रगृहीतधर्मा यास्याम इत्यवददाशु धरासुरन्तम् सन्ति स्म विप्रवरपञ्चसुता ममाद्यतेष्वेक एव नरवैरिमुखाय यातु इत्युक्त आहसनते सुतवध्ययाहं पापो भवानि तव हन्तमनोति धीरम् उक्तैव माह च पृथा तनये मदीये विद्यास्ति दिक्पतिभिरप्यविषह्य रूपा उक्तोऽपि नो गुरुभिरेष नियुक्त एतां वध्यस्तथापि न सुरासुरपालकैश्च उक्त्वैवमेत्य निखिलं च जगाद भीम उद्धर्ष आस सनिशम्य महास्वधर्मम् प्राप्तं विलोक्य तमतीव विघूर्णनेत्रं दृष्ट्वा जगादयमसूनुरुपेत्य चान्यैः मातः किमेष मुदितोऽतितरामिति स्म तस्मै च सा निखिलमाह स चाब्रवीत्ताम् कष्टं त्वया कृतमहो बलमेव यस्य सर्वे श्रिता वयममुञ्च विहंसि भीमम् यद्बाहुवीर्यपरमाश्रयतो हि राज्यमिच्छाम एव निखिलारिवधं स्वधर्मम् सोऽयं त्वयाद्य निशिचारिमुखाय मातः प्रस्थाप्यते वद ममाशुकयैव बुद्ध्या इत्युक्तवन्तममुमाह सुधीरबुद्धिः कुन्ती न पुत्रकनिहन्तुमयं हि शक्यः सर्वैः सुरैरसुरयोनिभिरप्यनेन चूर्णीकृतो हि शतशृङ्गगिरिः प्रसूत्याम् एष स्वयं हि मरुदेव नरात्मको भूत्को नाम हन्तुमिममाप्तबलो जगत्सु इत्येवमस्त्विति सतामवदत्परेद्युर्भीमो जगामशकटेन कृतोरुभोगः गत्वा त्वरन् बकवनाय सकाश आशु भीमः सपाय ससुभक्ष्यपयो घटाद्यैः युक्तं च शैलनिभमुत्तममन्नराशिं स्पर्शात् पुरैव नरभक्षितुरत्तुमैच्छत् तेनैव चान्नसमितौ परिभुज्यमान उत्पाट्यवृक्षममुमाद्रवदाशुरक्षः वामेन मारुतिरपोह्य तदा प्रहारान् हस्तेन भोज्यमखिलं सह भक्ष्यमादत् पीत्वा पयोत्वरित एनमवेक्षमाण आचम्यतेन युयुधे गुरुवृक्षशैलैः तेनाहतोऽथ बहुभिर्गिरिभिर्बलेन जग्राह चैनमथ भूमितले पिपेष आक्रम्य पादमपि पादतलेन तस्य दोर्भ्यां प्रगृह्य च परं विददार भीमः मृत्वा स चोरुतम एव जगाम पापो विष्णुद्विडेव हि शनैरनिवृत्तिचोग्रम् हत्वा तमक्षतबलो जगदन्तकं स यो राक्षसो नवश आसजरासुतस्य भौमस्य पूर्वमपि नो भरतस्य राज्ञो भीमो न्यधापयदमुष्य शरीरमग्रे द्वार्येव तत्प्रतिनिधाय पुरः स भीमः स्नात्वा जगाम निजसोदरपार्श्वमेव श्रुत्वास्य कर्म परमं तुतुषुः समेता मात्रा च ते तदनु भीतियुताः पुरस्थाः दृष्ट्वैव राक्षसशरीरमुरुप्रभीता ज्ञात्वैव हेतुभिरथ क्रमशो मृतं च विप्रस्य तस्य वचनादपि भीमसेन भग्नं निशम्य परमं तुतुषुश्च तस्मै अन्नात्मकं करममुष्य च सम्प्रचक्रुः सोऽप्येनमाशु नरसिंहवपुर्धरस्य चक्रे हरेस्तदनु सत्यवती सुतस्य विष्णोर्हि वाक्प्रमुदिताः प्रययुस्ततश्च उत्पत्तिपूर्वकथान् द्रुपदात्मजाया व्यासो ह्यनूच्य जगतां गुरुरीश्वरश्च
यातेत्यचोदयदथाप्यपरे द्विजाग्र्यास्तान् ब्राह्मणा इति भुजिर्भवितेति चोचुः। पूर्वं हि पार्षत इमान् जतुगेहदग्धान् श्रुत्वातिदुःखितमनाः पुनरेव मन्त्रः। याजोपयाजमुखनिःसृत एवमेष नासत्यतार्ह इति जीवनमेषु मेने। यत्र क्वचित् प्रतिवसन्ति निलीनरूपाः पार्था इति स्मसतु फल्गुनकारणेन। चक्रे स्वयंवरविघोषणमाशु राजस्वन्यैरधार्यधनुरीशवराच्च चक्रे। तत्काल एव वसुदेवसुतोऽपि कृष्णः सम्पूर्णनैजपरिबोधत एव सर्वम्। जानन्नपि स्म हलिना सहितो जगाम पार्थान् निशम्य च मृतानथ कुल्यहेतोः। सप्राप्य हस्तिनपुरं धृतराष्ट्रपुत्रान् संवञ्चयंस्तदनुसारि कथाश्च कृत्वा। भीष्मादिभिः परिगतो प्रियवज्जगामद्वारावतीमुदितपूर्णसुनित्यसौख्यः। तस्यान्तरे हृदिकसूनुरनन्तरं स्वं श्वाफल्किबुद्धिबलमाश्रित इत्युवाच। सत्राजिदेश हि पुरा प्रतिजज्ञयेनामस्मत्कृते स्वतनयां मणिना सहैव। सर्वांश्च नः पुनरसाववमत्य कृष्णायादात्सुतान् जहि च तन्निशिपापबुद्धिम्। आदाय रत्नमुपयाहि च नौ विरोधे कृष्णस्य दानपतिना सह साह्यमेमि। इत्युक्त आशुकुमतिः स तु पूर्वदेहे दैत्यो यतस्तदकरोदथ सत्यभामा। आनन्दसंविदपि लोकविडम्बनाय तद्देहमस्य तिलजे पतिमभ्युपागात्। श्रुत्वा तदीयवचनं भगवान् पुरीं स्वामायात एव तु निशम्य महोत्सवन्तम्। पाञ्चालराजपुरुषोदितमाशु वृष्णिवर्यैरगान्मुसलिना सह तत्पुरीञ्च। भीमोऽपि रुद्रवररक्षितराक्षसन्तं हत्वा तृणोपमतया हरिभक्तवन्द्यः। उष्याथ तत्र कतिचिद्दिनमच्युतस्य व्यासात्मनो वचनतः प्रययौ निजैश्च। माङ्गल्यमेतदतुलं प्रतियात शीघ्रं पाञ्चालकान् परमभोजनमत्र सिद्ध्येत्। विप्रैरितस्तत इतीरितवाक्यमेते शृण्वन्त एव परिचक्रमुरुत्तराशाम्। षण्णाञ्च मध्यगमुदीर्णभुजं विशालवक्षस्थलं बहुलपौरुषलक्षणञ्च। दृष्ट्वैव मारुतिमसावुपलप्स्यतीह कृष्णामिति स्म च वचः प्रवदन्ति विप्राः। रात्रौ दिवा च सततं पथि गच्छमानाः प्रापुः कदाचिदथ विष्णुपदीन्निशायाम्। सर्वस्य रक्षितुमगादिह पृष्ठतस्तु भीमोऽग्र एव शतमन्युसुतोऽन्तरेण्ये। प्राप्ते तदोल्मुखधरेऽर्जुन एव गङ्गां गन्धर्वराज इह चित्ररथोर्धरात्रे। दृष्ट्वैव विप्ररहितानुदकान्तरस्थः क्षत्रात्मजा इति हि दर्शयितुं स चागात्। हन्तास्मि वो ह्युपगतानुदकान्तमस्या नद्याश्च मर्त्यचरणाय निषिद्धकाले। इत्थं वदन्तममुमाह सुरेन्द्रसूनुर्गन्धर्वनास्त्रविदुषां भयमस्ति तेद्य। सर्वं हि फेनवदिदं बहुलं बलन्तेनार्थप्रदं भवति चास्त्रविधिप्रयुक्तम्। इत्युक्तवन्तममुत्तमयानसंस्थो बाणान् क्षिपन्नभिससार सुरेशभृत्यः। आग्नेयमस्त्रमभिमन्त्र्य तदोल्मुखे स चिक्षेपशक्रतनयोऽस्य रथश्च दग्धः। तञ्चाग्निना परिगृहीतमभिप्रगृह्य केशेषु सञ्चकर्षाशु सुरेन्द्रसूनुः। पार्थेन सन्धर्षितः शरणं जगामधर्मात्मजं तमपि सोऽथ निजास्त्रमुग्रम्। सञ्जह्रयेव तत आस च नामतो सावङ्गारवर्ण इति वर्णविपर्ययेण। गन्धर्व उल्बणसुरक्ततनुः स भूत्वा स्वर्णावदात उत पूर्वमुपेत्य सख्यम्। पार्थेन दुर्लभमहास्त्रमिदं ययाचे जानन्नपि स्म न हि तादृशमेष वेद। विद्यासुशिक्षिततमा हि सुरेन्द्रसूनौ तामस्य चावददसावपि कालतोऽस्मै। गन्धर्वगामवददन्वगदृश्यविद्यां पश्चादिति स्म पुरुहूतसुतस्य वाक्यात्।
आधिक्यतस्वगतसंविद एव साम्ये नैवेच्छति स्म निमयं स धनञ्जयोऽत्र धर्मार्थमेव सतुतां परिदाय तस्मै कालेन संविदमुष्य च धर्मतो यात् पार्थेन सोऽपि बहुलाश्च कथाः कथित्वा धौम्यस्य सङ्ग्रहणमाह पुरोहितत्वे दास्यामि दिव्यतुरगानिति सोऽर्जुनाय वाचन्निगद्य दिवमारुहदप्यगुस्ते ते धौम्यमाप्य च पुरोधसमुत्तमज्ञं विप्रात्मजोपमतया विविशुः पुरञ्च पाञ्चालकस्य निखिलान् ददृशुश्च तत्र मूर्धाभिषिक्तसमितिं समलङ्कृताञ्च राजन्यमण्डलमुदीक्ष्य सुपूर्णमत्र कृष्णां प्रगृह्य सहजः प्रगृहीतमालाम् तेषाञ्च मध्यमगमत्कुलवीर्यसम्पद्युक्तां विभूतिमथ चाह समस्तराज्ञाम् तांश्च प्रदर्श्य सकलान् सहुताशनांश्चापञ्च तत्प्रतिनिधाय स पञ्चबाणम् आहाभिभाष्य सकलान् नृपतीनथोच्चैर्दीप्यद्धुताशनवपुर्घनतुल्यघोषः एतेन कार्मुकवरेण तरूपरिस्थमत्स्यावभासमुदके प्रतिवीक्ष्य येन एतैः शरैः प्रतिहतो भवतीह मत्स्यः कृष्णानुयास्यति तमद्य नरेन्द्रवीराः इत्यस्य वाक्यमनुसर्वनरेन्द्रपुत्रा उत्तस्थुरुद्धतमदाश्चलकुण्डलास्याः अस्त्रं बलं च बहुनैजमभीक्षमाणाः स्पर्धन्त एव च मिथः समलङ्कृताङ्गाः केचिन्निरीक्ष्य धनुरेत्यनमे सुशक्यमित्येव चापययुरन्य उत प्रचाल्य तत्राससाद शिशुपाल उरुप्रतापः सङ्गृह्य तत्समधिरोपणयत्न आसीत् माशान्तराय स चकर्ष यदैव कोट्या उन्नम्य तत्प्रतिजघानतमेव चाशु अन्यत्र फल्गुनत एतदशक्यमेवेत्यञ्जो गिरीशवरतः स ययौ च भग्नः मद्रेशयेच्च चकृषे स्थविरोऽपि वीर्याच्चेदीशतोऽप्यधिकमेव समुद्गमात्रे शिष्टे मुना प्रतिहतः स ययावशक्यं मत्वात्मनस्तदनुभूपतयो विषण्णाः सन्नेषु भूपतिषु मागध आससादसोऽवज्ञयैव बलवीर्यमदेन दृप्तः चापञ्चकर्षचलपादतलो बलेन शिष्टे ससर्षपमितेऽभिहतो मुनैव जानुन्यमुष्यधरणीं ययतुस्तदैव दर्पेण चास्थिरपदस्थितिमात्रहेतोः रौद्राद्वरात् स जडताङ्गमितोऽथ राजा राज्ञां मुखान्यनभिवीक्ष्य ययौ स्वराष्ट्रम् प्रायो गतास्तमनुभूपतयोऽथ कर्णो दुर्योधनार्थमनुगृह्य धनुश्चकर्ष रामादुपात्तशुभशिक्षितमात्रतो सौरोमावशिष्टमकरोद्धनुषोऽन्तमाशु तस्मिंश्च तेन विहते प्रतिसन्निवृत्ते भीमार्जुनौ द्विजसदस्युपसन्निविष्टौ उत्तस्थतु रविशशिप्रतिमानरूपौ विप्रेषु तत्र च भिया विनिवारयत्सु विप्राश्च केचिदतियुक्तमिमौ हि वीरौ देवोपमाविति वचो जगदुस्ततस्तौ दृष्ट्वैव कृष्णमुखपङ्कजमाशु चापसान्निध्यमाययतुरुत्तमवीर्यसारौ तत्रार्जुनः पवनजात् प्रियतोऽप्यनुज्ञामादाय केशवमजं मनसा प्रणम्य कृत्वा गुणान्वितमदो धनुरश्रमेण यन्त्रान्तरेण सशरैरधुनोच्चलक्ष्यम् कृष्णा तदास्य विदधे नवकञ्जमालां मध्ये च तां प्रतिविधाय नरेन्द्रपुत्रौ भीमार्जुनौ यतुरच्युतमाभिनम्य क्षुब्धस्तदा नृपवराब्धिरिमावधावत् द्रष्टुं हि केवलगतिर्न तु कन्यकाया अर्थे न चापमिह वृष्णिवराः स्पृशन्तु इत्याज्ञयैव वरचक्रधरस्य लिप्सामन्यत्र चक्रुरिह नैव यदुप्रवीराः भीमस्तु राजसमितिं प्रति सम्प्रयातान् दृष्ट्वैव योजनदशोच्छ्रयमाशु वृक्षम् आरुज्य सर्वनृपतीनभितोऽप्यतिष्ठद्दृष्ट्वा पलायनपराश्च बभूवुरेते भीमोऽयमेष पुरुहूतसुतोऽन्य एते पार्था इति स्म हलिने हरिरभ्यवोचत्
दृष्ट्वैव सोऽपि मुदमापशिनेश्च पौत्रः खड्गं प्रगृह्य हर्षात् परिपुप्लुवेत्र प्रीतेषु सर्वयदुषु प्रपलायितेषु दुर्योधनादिनृपतिष्वखिलेषु भीमात् कर्णोऽभ्ययाद्धरिहयात्मजमाशु मद्रराजो जगामपवनात्मजमेव वीरः विप्रेषु दण्डपटदर्भमहाजिनानि कोपात् क्षिपत्सु न विनाशनमत्र भूयात् क्षत्रस्य वैरत इति द्रुपदे च कृष्णं विप्रांश्च याचति समारुतिरारशल्यम् वृक्षन्त्वसौ प्रतिनिधाय च मद्रराजन् दोर्भ्यां प्रगृह्य जवतो गगने निधाय बन्धुत्वतो भुवि शनैरदधात् स तस्य विज्ञाय वीर्यमगमन्निजराजधानीम् पार्थोऽपि तेन धनुषा युयुधे स्म कर्णं सोऽप्यत्र बाहुबलमाविरमुत्र चक्रे तौ धन्विनामनुपमौ चिरमस्य ताञ्च सूर्यात्मजोऽत्र वचनं व्यथितो बभाषे त्वं फल्गुनो हरिहयो द्विजसत्तमो वा मूर्तन्न मे प्रमुखतस्थितिमन्ययीष्टे यो वास्मि कोऽपि यदि ते क्षममद्य बाणान् मुञ्चान्यथैः रणतस्त्विति पार्थ आह कार्यन्न मे द्विजवरैः प्रतियोधनेनेत्युक्त्वा ययौ रविसुतस्य सुयोधनाद्यैः नागाह्वयं पुरमथ द्रुपदात्मजान् तामादाय चार्जुनयुतः प्रययौ स भीमः अग्नेष्विपुत्रसहितश्च तु धर्मसूनुः प्रायात् कुलालगृहमन्वपि भीमपार्थौ भिक्षेति तैरभिहिते प्रजगादकुन्ती भुन्ध्वं समस्तश इति प्रददर्शकन्याम् प्रामादिकञ्च वचनन्न मृषातयोक्तं प्रायो हि तेन कथमेतदिति स्म चिन्ता तेषां बभूव वसुदेवसुतो हरिश्च तत्रा जगाम परमेण हि सौहृदेन सम्भाष्यतैः स भगवानमितात्मशक्तिः प्रायान्निजां पुरममायदुभिः समस्तैः ज्ञातुं च तान्निशिसतु द्रुपदः स्वपुत्रं प्रास्थापयत् स च विलीन इमानपश्यत् भिक्षान्न भोजिन उतो भगिनीन्निजाञ्च तत्रातितृप्तहृदयामथ युद्धवार्ताम् तेषान्निशम्य नदतां घनवद्गभीरं क्षत्रोत्तमा इति मतिं स चकारवीरः प्रातस्तु तस्य जनितुर्वचसा पुरोधास्तान् प्राप्य मन्त्रविधिना मरुदात्मजेन सम्पूजितोति विदुषा प्रतिगृह्यतांश्च प्रावेशयन् नृपतिगेहममैव मात्रा तानागतान् समभिपूज्य निजात्मजाञ्च विप्रादियोग्यपृथगुक्तपदार्थजातैः पूर्णान् गृहांश्चतुर एव दिदेश राजा तत्रायुधादिपरिपूर्णगृहञ्च ते गुः चेष्टास्वराकृतिविवक्षितवीर्यशौर्यप्रागल्भ्यपूर्वकगुणैः शितिभर्तृपुत्रान् विज्ञायतान् द्रुपदयेत्य च धर्मसूनुं पप्रच्छकोऽसि नरवर्यवदस्व सत्यम् सप्राहमन्दहसितः किमिहाद्य राजन् पूर्वं हि वर्णविषयेन विशेष उक्तः पुत्रीकृते तव सुतेन तु लक्ष्यवेध उक्तो नरेन्द्रसमितौ सकृतोऽप्यनेन एवं ब्रुवाणमथ तं पृथया सहैव राजा वदेति पुनरेव यया च एषः सर्वं पृथाप्यवदतां स च तेन तुष्टो वाचं जगादकृतकृत्य इहासमद्य पार्थार्थमेव हि मयैष कृतः प्रयत्नत्वं फल्गुनोऽन्य उत वाद्यकरं सुतायाः गृह्णात्वितीरित इमं स तु धर्मसूनुराह स्म सर्व इति मे मनसि प्ररूढम् नात्र प्रमा मम हृदि प्रतिभात्यथापि धर्माचला मम मतिर्हितदेव मानम् इत्युक्तवत्यपि सहैव सुतेन राजा नैवैच्छदत्र भगवानगमच्च कृष्णः व्यासन्तमीक्ष्य भगवन्तमगण्यपूर्णनित्याव्ययात्मगुणमाशु समस्त एव नत्वाभिपूज्य वरपीठगतस्य चाज्ञामादाय चोपविविशुः सहितास्तदन्ते कृष्णस्तदाह नृपतिं प्रतिदेहि कन्यां सर्वेभ्य एव वृषवायुपुरन्दरा हि नासत्यदस्रसहिता इम एव इन्द्राः पूर्वे च सम्प्रतितनश्च हरेर्हि पश्चात्
येषां स्त्रियश्च निखिला अपि चैकदेहा पुत्री तवैव न ततोऽत्र विरुद्धता हि इत्युक्तवत्यपि यदा द्रुपदश्चकारसंवादिनीन्न धियमेन मथाह कृष्णः दिव्यं हि दर्शनमिदं तव दत्तमद्य पश्याशु पाण्डुतनयान् दिवि संस्थितांस्त्वम् एताञ्च ते दुहितरं सहतैः पृथक् स्थान् तल्लक्षणैः सह ततः कुरुते यथेष्टम् इत्युक्तवाक्यमनुतान् सददर्श राजा कृष्णप्रसादबलतो दिवि तादृशांश्च एतान् निशाम्य चरणौ जगदीशितुश्च भीतो जगाम शरणं तदनादरेण दत्त्वा भयं स भगवान् द्रुपदस्य कार्ये तेनोमिति स्म कथिते स्वयमेव सर्वां वैवाहिकीं कृतिमथ व्यदधाच्च धौम्ययुक्तः क्रमेण जगृहुर्निखिलाश्च पाणिम् पाञ्चालकेषु च महोत्सव आस राजा तुष्टो भवत्सह सुतैः स्वजनैश्च सर्वैः पौरैश्च जानपदिकैश्च यथैव रामे दत्त्वा सुतान् जनक आपमुदन्ततोऽनु उद्वाह्य तत्र निवसत्सु च पाण्डवेषु श्रुत्वैव रामसहितः सह यादवैश्च आदाय पारिबर्हं बहुलं स कृष्ण आयान्मुदैव पृथया सहितांश्च पार्थान् दृष्ट्वैव तं मुमुदुराशु कुरु प्रवीरा आश्लिष्य कृष्णमथने मुरसौ च कृष्णाम् दृष्ट्वा प्रदाय गृहयोग्यसमस्तभाण्डं सौवर्णमेभ्य उरुभूषणमच्युतोदात् देवाङ्गयोग्यशुभकुण्डलहारमौलिकेयूरवस्त्रसहितान्युरुभूषणानि षण्णां पृथक् पृथगदात् पृथगेव योग्यान्यन्यद्ददावथ पितृष्वसुरात्मयोग्यम् रत्नानि गोगजतुरङ्गरथान् सुवर्णभारान् बहूनपि ददावथ चाशिषोग्र्याः व्यासोऽप्यदादिह परत्र च पार्षतोऽपि भूषारथाश्वगजरत्नसुकाञ्चनानि दासीश्च दाससहिताः शुभरूपवेषाः साहस्रशो ददतुरत्र हरिर्नृपश्च तासां विचित्रवसनान्युरुरत्नमालाः प्रत्येकशो ददतुरप्युरुभूषणानाम् मासान् बहूनपि विहृत्य सहैव पार्थैः कृष्णो ययौ यदुपुरीं सहितोऽग्रजेन अन्तर्हिते भगवति प्रततो रुषक्तौ व्यासे च वत्सरमिहोषुरिमे च पार्थाः वैचित्रवीर्यतनयाः सहसौ बलेन कर्णेन सिन्धुपतिना रथहस्तियोधैः भूरिश्रवः प्रभृतिभिश्च सहैव हन्तुं पाञ्चालराजमगुरेत्यपुरीं पुनस्ते तैरर्दिते स्वपुर आशु ससोमकानां राजा सुतैः सह ससैनिक उद्गतोऽभूत् तेषां च तस्य च बभूव महान् विमर्दः पुत्रौ च तस्य निहतौ विधुताश्च सेनाः चित्रे हते समर आशु सचित्रकेतौ धावत्सु सैनिकवरेषु च पार्षतस्य पार्थारथैरभिययुर्धृतचापबाणा वैचित्रवीर्यतनयान् रविसूनुयुक्तान् तैस्तेषु पञ्चसु समं प्रतियोधयत्सु भूरिश्रवाः सरविजो विरथं चकार शक्रात्मजं तदनु पर्वतसन्निकाशं दोर्भ्यां तु मारुतिरुरुन्तरुमुद्बबर्ह आयान्तमीक्ष्य तरुहस्तमिमं समीरसूनुं सुयोधनमुखा निखिलाः सकर्णाः भूरिश्रवाः शकुनि भूरिजयद्रथाश्च सर्वेऽपि दुद्रुवुरथो विविशुः पुरं स्वम् ज्ञात्वा समस्तमपि तद्विदुरोग्रजं स्वं वर्धन्त एव तनया भवतो नरेन्द्र इत्याहसोऽपि मुदितः स्वसुतेन कृष्णा प्राप्तेति भूषणवराण्यदिशच्च वासः पार्था इति स्म विदुरो वददाशु सोऽपि स्वाकारगूहनपरो यदि तर्ह्यतीव भद्रं मृता न हि पृथा सहिताः स्म पार्थास्तेषां प्रवृत्तिमपि मे वद सर्वशस्त्वम् इत्युक्त आह विदुरः स हिडिम्बवध्या पूर्वां प्रवृत्तिमखिलामपि लक्ष्यवेधम् उद्वाहमप्यथ नदीजमुखाश्च सर्वे तुष्टा बभूवुरपि वत्सरमूषुरेवम् श्रुत्वाथ कृष्णमुपयातमुरुप्रदाय रत्नं च पाण्डुतनयेषु गतं पुनश्च
तातप्यमानहृदयास्तु सुयोधनाद्या मन्त्रं प्रचक्रुरथ कर्णमुखाययुश्च युद्धाय तेषु पुनरेव रथैः प्रयातेष्वाहाग्रजं सविदुरोऽपि नदीजमुख्यान् एते हि पापतमचेतस एत्यपार्थान् युद्धाय मृत्युमुपयान्ति न संशयोऽत्र भीमार्जुनौ विषहितुं न हि कश्चनास्ति सामर्थ्ययुक्सुरवरेष्वपि वर्धितास्ते ज्ञात्वैव वत्सरत एव महानधर्मस्तेषामुपेक्षणकृतस्तदलन्नियुङ्क्ष्व आनीतये च विनियुज्य सुसान्त्वपूर्वमानीय योजय नृपेषु तथार्धराज्यम् एवं कृते तव भवेत् कुलवृद्धये हि धर्माय चोभयविनाशकरोऽन्यथा स्याः इत्युक्तवत्यनुतथेत्यवदन्नदीजो द्रोणः कृपश्च विदुरं स नृपोऽप्युवाच याह्यानयेति स च वेगवतारथेन तत्रागमत्तदनुतैरभिपूजितश्च तत्काल एव वसुदेवसुतश्च कृष्णो व्यासश्च तानुपसमेत्य दुरन्तशक्ति आदाय कुन्तिसहितान् विदुरेण युक्तौ नागाह्वयं पुरमितां सह भार्ययैव तेष्वागतेषु सुमहानभवत्प्रहर्षः पौरस्य जानपदिकस्य जनस्य चोच्चैः भीष्मादिकाश्च मुदिताः प्रतिपूज्य गेहमावेशयन् सह नृपेण महोत्सवेन ऊषुस्ततश्च निजपुत्रकदुर्विनीत्या कृष्णानिमित्तमुरुभीतित आह भीमात् कुन्तिप्रयाहि सहिता स्नुषया गृहं स्वं भीमाद्बिभेमि निजपुत्रकदुर्विनीत्या कृष्णात् त्रिलोकवनिताधिकरूपसारा यस्मादिति स्म ससुता प्रययौ गृहं सा ऊषुस्तथैव परिवत्सरपञ्चकन्ते पाण्डोर्गृहे सुसुखिनोऽखिलभोगयुक्ताः कृष्णा च तेषु पृथगेव चतुस्वरूपा रेमे तथैकतनुरप्यभिमानि भेदात् कन्यैव सा भवदतः प्रतिवासरञ्च जन्मा भवध्यभिमतेः पृथगेव नाशात् प्रायो हि नाभिमतिनाशमवापवाणी तस्मान्मरुच्च सकलेष्वभिविष्ट आसीत् धर्मात्मजादिषु मरुत्प्रतिविष्ट येषां बुद्धिं विमोह्य रमते सततन्तया यत् शुद्धैव सा हि तत एव दिने दिने च सम्मोहतो मरणवद्भवतीह कन्या नो सुप्तिवत्विदमतोऽन्यवशत्वतो हि देहस्य संस्मृतित एव हरेर्नमोहः नावेशवच्च तत एव मृते स्वरूपमेतत्त्वतः प्रतिदिनं जननाद्धिकन्या एवं स वायुरनुविष्टयुधिष्ठिरादिभीमात्मनैव रमते सततन्तयैकः अन्यादृशा हि सुरभुक्तिरतोऽन्यरूपा मानुष्यभुक्तिरिति नात्र विचार्यमस्ति वासिष्ठयादववृषावपि केशवौ तौ तत्रोषतुः परमसौहृदतो हि तेषु ताभ्यामनन्तगुणपूर्णसुखात्मकाभ्यां पार्थाश्च ते मुमुदिरे युतसत्कथाभिः पूर्वं हि तेषु वनगेषु बभूव काशिराज्ञः सुता कृत उरुक्षितिपालयोगः तत्र स्वयंवरगतान् धृतराष्ट्रपुत्रः कन्यां बलाज्जगृह आत्मबलातिदृप्तः पूर्वं हि राजगणने मगधाधिराजः सङ्ख्यात इत्यतिरुषा प्रगृहीतकन्ये दुर्योधने नृपतयो युयुधुस्मतेन भग्नाश्च कर्णसहितेन सहानुजेन भग्नेषु तेषु पुनरात्तशरासनेषु कर्णो जगादधृतराष्ट्रसुतं प्रयाहि युक्तः सहोदरजनैर्गुरुभीष्ममुख्ययुक्तस्य तेन पुरमेत्य हि धर्षणेशाः एकान्ततो जयमवीक्ष्य च नानुयाति बार्हद्रथः पुरगतस्य जयेन निष्ठा द्रौणिं हि रुद्रतनुमेष सदा विजानन्नो तेन युद्धमभिवाञ्छति रुद्रभक्तः एकोऽहमेव नृपतीन् प्रतियोधयिष्य एतैर्मयि प्रविजितेऽपि न तेऽस्त्यकीर्तिः एकञ्च तेऽनुजमिमे यदि पौरुषेण गृह्णीयुरत्र तव कीर्तिरुपैति नाशम् भीष्मादयोऽपि न हि योधयितुं समर्था राज्ञा ह्यनेन तत एव हि बाह्लिकोऽस्य
भृत्यो बभूव न हि भीष्ममयं युधेगाद्राजा न हीति न च तेन विरोध आसीत् इत्युक्त आशु स विमृश्य ययौ पुरं स्वं कर्णोऽपि तैः प्रतियुयोध जिगाय चैनान् कर्णस्य वीर्यमगणय्य जरासुतोऽपि ह्येकैकमेव नृपतिं सदिदेश योद्धुम् सर्वेषु तेषु विजितेष्वभिजग्मिवान् स योद्धुं बृहद्रथसुतोऽप्यमुना रथेन तञ्चैव रामवरतो विरथं विशस्त्रं चक्रे स चैनमथ मुष्टिभिरभ्युपेतौ सन्धौ यदैव जरया प्रतिसन्धितस्य कर्णो जघाननपरत्र तुतोष राजा न ज्ञातमेतदपि हो हलिना तदेतज्ज्ञातं त्वया भवततो मम भृत्य एवं विधं सुकुशलं बहुयुद्धशौण्डन्न त्वां हनिष्य उत ते पितुरेव पूर्वम् बाह्वोर्बलादभिघृतं हि मयाङ्गराज्यं तत्त्वं गृहाण युधि कर्मकरश्च मे स्याः इत्युक्त आशु स तथैव चकार कर्णः पूर्वं हि तस्य निजराज्यपदैकदेशः दुर्योधनेन विहितो मगधाधिराजं जित्वा वृकोदरहृतः पितुरेव दत्तः अङ्गाधिराज्यमुपलभ्य जरासुतस्य स्नेहं च सूर्यसुत आशु कुरून् जगाम दृष्ट्वैव तं मुमुदिरे धृतराष्ट्रपुत्रानानेन तुल्यमधिजग्मुरतो हरिं च उद्वाह्यकाशितनयां गिरिजाभिविष्टां साक्षान्नरेषु जनितां प्रथमामलक्ष्मीं तस्यां सुतं त्वजनयत्पुर आसयोक्षः कन्यां पुरा प्रियतमां च षडाननस्य पुत्रो बभूव स तु लक्षणनामधेयः सा लक्षणेत्यधिकरूपगुणा स कन्या तस्यानुजाश्च निजयोग्यगुणा अवापुर्भार्याः पुनश्च स सुयोधन आपभार्याः पूर्वं सुरान्तक इति प्रथितः सुतो भूद्दुःशासनस्य तदनु प्रतितप्यमानाः दृष्ट्वैव पार्थबलवीर्यगुणान् समृद्धिन्ताञ्चैव ते प्रतिययुस्म कलिङ्गदेशम् आसीत् स्वयंवर उतात्र कलिङ्गराजपुत्र्याः सुवज्र इति यं प्रवदन्ति भूपाः रौद्राद्वरादविजितस्य च तस्य कन्यान् दृप्तो बलात् स जगृहे धृतराष्ट्रसूनुः तत्राथ रुद्रवरतः स जरासुतेन युक्तो बबन्ध च सुयोधनमाशु जित्वा कर्णः पराद्रवदिह स्म सुतेषु पाण्डोर्यस्मात् स्पृधागमदतः स पराजितोऽभूत् दुर्योधनेऽनुजजनैः सह तैर्गृहीते भीष्माम्बिकेय विदुराग्रजवाक्यनुन्नः भीमो विजित्य नृपतीन् स जरासुतांस्तान् हत्वा सुवज्रममुचत् धृतराष्ट्रपुत्रान् तेऽपि स्म कर्णसहितामृतकप्रतीकानागाह्वयं पुरमथाययुरप्यमीषाम् दृष्ट्वा विरोधमवदन् नृपतिश्च धर्मपुत्रं पुरन्दरकृतस्थलमाशु याहि तत्रार्धराज्यमनुभुङ्क्ष्व सहानुजैस्त्वं कोशार्धमेव च गृहाण पुरा हि शक्रः तत्राभिषिक्त उत कञ्जभवादिदेवैस्तत्रस्थ एव स चकार चिरं च राज्यम् त्वं वीरशक्रसम एव ततस्तवैव योग्यं पुरं तदत आश्वभिषेचयामि इत्युक्त आह स युधिष्ठिर ओमिति स्म चक्रेऽभिषेकमपि तस्य स आम्बिकेयः तस्याभिषेकमकरोत् प्रथमं स कृष्णो वासिष्ठनन्दन उरुर्भवचक्रवर्ती यष्टाश्वमेधनिखिलात्मकराजसूयपूर्वैर्मखैः सततमेव च धर्मशीलः इत्येव पार्षदसुतासहितेऽभिषिक्ते कृष्णोऽपि वृष्णिवृषभः स तथाभ्यषिञ्चत् एवं च मारुतिशिरस्यभिषेकमेतौ सञ्चक्रतु स्म युवराजपदे स भार्यम् भीमे च पार्षदसुतासहितेऽभिषिक्ते ताभ्यामनन्तसुखशक्तिचिदात्मकाभ्याम् अन्यैश्च विप्रवृषभैः सुकृतेऽभिषेके धर्मात्मजानो मुमुदुर्निखिलाश्च सन्तः तस्मिन् महोत्सववरे दिनसप्तकानुवृत्ते वसिष्ठवृषभेण च वृष्णिपेन कृष्णेन ते ययुरमा पृथया तया च पाञ्चालराजसुतया स्थलमिन्द्रवासम्
कोशस्य चार्धसहितास्तु यदैव पार्था गच्छन्ति ताननुययुर्निखिलाश्च पौराः ऊचुश्च हा बत सुयोधन एष पापो दूरे चकारननु पाण्डुसुतान् गुणाढ्यान् भीमप्रतापमवलम्ब्य कलिङ्गबन्धान् मुक्तः सुतामपि हितस्य पुरन्निनाय द्वेष्ट्येवमप्यतिबलान् हि सदैव पार्थान् यामो वयं गुणिभिरद्य सहैव पार्थैः आज्ञापयत्यपि सभेरिरवेण पार्थान्नैवानुगच्छत यदि व्रजथानुवोद्य वित्तं हरिष्य इह सर्वमपीति तच्च पापः करोतु न वयं विजहाम पार्थान् सद्भिर्हि सङ्गतिरिहैव सुखस्य हेतुर्मोक्षैकहेतुरथ तद्विपरीतमन्यत् तस्माद्व्रजेम सह पाण्डुसुतैर्हि शक्रप्रस्थन्त्विति स्म धृतचेतस आह धर्मः प्रीतिर्यदि स्म भवतां मयि सानुजेस्ति तिष्ठध्वमत्र पितुरेव हि शासने मे कीर्तिर्हि वोऽनुगमनात् पितुरत्ययेन नश्येन्न इत्यनुसरध्वमिहाम्बिकेयम् प्राप्याथ शक्रपुरमस्मरताञ्च कृष्णौ देवेशवर्धकिमथागमदत्र सोऽपि वासिष्ठपेन यदुपेन च पाण्डवानां रत्नोत्करं कुरुपुरं पुरुहूतपुर्याः सादृश्यतस्त्विति नियुक्त उभौ प्रणम्य सर्वेश्वरौ सकृतवांश्च पुरं तथैव देशञ्च नातिजनसंवृतमन्यदेशसंस्थैर्जनैरभिपुपूरिर आशु पार्थाः तेषां गुणैर्हरिपदानतिहेतुतश्च राष्ट्रान्तरा इह शुभा वसति स्म चक्रुः प्रस्थाप्य दूरमनुजस्य सुतान् स राजा चक्रेऽभिषेकमपि तत्र सुयोधनस्य दुःशासनञ्च युवराजमसौ विधाय मेने कृतार्थमिव च स्वमशान्तकामः पार्थाश्च ते मुमुदुरत्र वसिष्ठवृष्णिवर्योदितानखिलतत्त्वविनिर्णयांस्तु शृण्वन्त एव हि सदा पृथिवीं च धर्माद् भुञ्जन्त आश्रितरमापतिपादयुग्माः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये पाण्डवराज्यलाभो नाम 19विंशोऽध्यायः। श्रीमध्वेषार्पणमस्तु।